क्षम्यताम् अध्यापिके। भवतां कृते तु एतत् चित्रं सामान्यमेव दृश्यते, परन्तु मम कृते इतोपि 48 दिनानि एव सन्ति वैद्योपाधिं प्राप्तुम्। धन्यवादः। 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 मम पत्रसञ्चिका कुत्र अस्ति भोः? इदानीं भवतः आरोग्यं कथमस्ति? लक्षणानि न्यूनानि अभवन् वा? आं वैद्य, केचन लक्षणानि न्यूनानि अभवन्, परन्तु पूर्ववदेव अस्मिन् मासे अपि भवत्यै अनुवासनमस्ति दद्मः। सुखप्रसवार्थम्। आम् अस्तु वैद्य। पूर्वोक्तपथ्याहारान् अनुसरति वा? अहम् अद्य औषधद्वयं ददामि, सम्यक् स्वीकरोतु। हा? शष्कुली? मत्प्रकारक एव त्वम्। अहं शीघ्रम् आगतवती। त्वं किमर्थं विलम्बेन आगच्छसि? त्वमेव चिकित्सां कुरु। एषः वा? एषः वा? संस्कृतभारत्याः लघुचलच्चित्रार्थं गच्छावः वा? आम् ए! अवश्यम्। तव नाम किम्? नाश्रुतं वा? पश्यतु एतेव ते। एषः मम प्रदेशः। शष्कुल्यः मुखे त्वं जानाति वा? पुरातनविषयां कृपया विस्मरतु। क्षम्यताम्। अस्मिन् रोगार्थम् आयुर्वेदे एव उत्तमचिकित्सा अस्ति इति मया श्रुतम्। अतः कृपया रोगनिवारणं करोतु। तत्सर्वं मा चिन्तयतु, शीघ्रं स्वस्थः भविष्यति। किमभवत् भोः? किमर्थं चिन्ताग्रस्ता अस्मि? आमवातरोगिणः बहुविधप्रयत्नानन्तरमपि फलमेव न लभ्यते। किं वा करोम्यहम्? मम विषयमपि कठिनमस्ति। दारुणकुष्ठरोगी। अस्माकं ग्रन्थेषु बहुविधाः चिकित्साः भवन्ति किल? अतः वयं ग्रन्थालयं गत्वा पुराणचिकित्साविषये पश्यामः। उत्तमयोजना। ग्रन्थालयं गच्छामः। धन्यवादः। मह्यं लब्धम्, आगच्छन्तु। कलांशव्योषसंयुक्तं गन्धकं श्लक्ष्णचूर्णितम् अरत्नीमात्रिवस्त्रे तत् विप्रकीर्य विवेष्ट्यतत् सूत्रेण वेष्टमित्वा यामं तैले निमज्जयेत् घृत्वा सन्दंशतो वर्तेर्मद्यं प्रज्वालये च तम् घृतो निपतितो गन्धो बिन्दुशः काचभाजने एतस्य कृते औषधपरिवर्तनं कुर्मः वा? एतदेव भवतः पथ्यभोजनं, स्वीकृत्य खादतु। एतदेव पथ्यभोजनं वा? इदानीं शष्कुल्यः मुखे त्वं जानाति वा? चिकित्सालयात् श्वः भवतः मुक्तिः भवति, अतः आरोग्यं सम्यक् रक्षतु। यद्यपि अहं भवतीं निन्दितवान्, तथापि मम आरोग्यस्य रक्षां कृतवती। अधुना आयुर्वेदस्य गाम्भीर्यं च अवगच्छामि। अस्य प्रदेशस्य परिषदः अस्मि। भवती एकं पारितोषिकं दातुम् इच्छामि। आदरः। महिलानां कृते आदरः एव आवश्यकः। अहं वैद्यः अस्मि। इयं तु सेवा, न तु व्यापारः। एकनिमिषं, मम जीवनपाठनाय एकचित्रं स्वीकर्तुं। परन्तु मम कृते एतत् चित्रं मम जीवने एकः मुख्यः अंशः वर्तते। मत्सदृशी एव अन्येषां वैद्यानां कृते अपि एतादृशं जीवने एकक्षणं भवति। अतः एतत् लघुचलच्चित्रं लोके विद्यमानानां सर्वेषाम् आयुर्वेदाचार्याणां कृते सादरं सविनयं च समर्पयामि।